विपंचा गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने त्वदीयैर्माधुर्यैः अपलपिततन्त्रीकलरवां निजां वीणां वाणीं निचुलयति चोळेन निभृतम् विपंचा गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने त्वदीयैर्माधुर्यैः अपलपिततन्त्रीकलरवां निजां वीणां वाणीं निचुलयति चोळेन निभृतम् विपंचा गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने त्वदीयैर्माधुर्यैः अपलपिततन्त्रीकलरवां निजां वीणां वाणीं निचुलयति चोळेन निभृतम् विपंचा गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने त्वदीयैर्माधुर्यैः अपलपिततन्त्रीकलरवां निजां वीणां वाणीं निचुलयति चोळेन निभृतम् विपंचा गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने त्वदीयैर्माधुर्यैः अपलपिततन्त्रीकलरवां निजां वीणां वाणीं निचुलयति चोळेन निभृतम् विपंचा गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने त्वदीयैर्माधुर्यैः अपलपिततन्त्रीकलरवां निजां वीणां वाणीं निचुलयति चोळेन निभृतम् विपंचा गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने त्वदीयैर्माधुर्यैः अपलपिततन्त्रीकलरवां निजां वीणां वाणीं निचुलयति चोळेन निभृतम् विपंचा गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं
चलित शिरसा साधुवचने त्वदीयैर्माधुर्यैः अपलपित तन्त्रीकलरवां निजां वीणां वाणीं निचुलयति चोळेन निभृतम्। विपञ्च्या गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने त्वदीयैर्माधुर्यैः अपलपिततन्त्रीकलरवां निजां वीणां वाणीं निचुलयति चोळेन निभृतम्। विपञ्च्या गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने त्वदीयैर्माधुर्यैः अपलपिततन्त्रीकलरवां निजां वीणां वाणीं निचुलयति चोळेन निभृतम्। विपञ्च्या गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने त्वदीयैर्माधुर्यैः अपलपिततन्त्रीकलरवां निजां वीणां वाणीं निचुलयति चोळेन निभृतम्। विपञ्च्या गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने त्वदीयैर्माधुर्यैः अपलपिततन्त्रीकलरवां निजां वीणां वाणीं निचुलयति चोळेन निभृतम्। विपञ्च्या गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने त्वदीयैर्माधुर्यैः अपलपिततन्त्रीकलरवां निजां वीणां वाणीं निचुलयति चोळेन निभृतम्। विपञ्च्या गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने त्वदीयैर्माधुर्यैः अपलपिततन्त्रीकलरवां निजां वीणां वाणीं निचुलयति चोळेन निभृतम्। विपञ्च्या गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने त्वदीयैर्माधुर्यैः अपलपिततन्त्रीकलरवां निजां वीणां वाणीं
निचुलयति चोळेन निभृतम्। विपञ्चा गायन्ति विविधमपदानं पशुपते त्वयारब्धे वक्तुं चलितशिरसा साधुवचने त्वदीयैर्माधुर्यैः अपलपिततन्त्रीकलरवां निजां वीणां वाणीं निचुलयति चोळेन निभृतम्। विपञ्चा गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने त्वदीयैर्माधुर्यैः अपलपिततन्त्रीकलरवां निजां वीणां वाणीं निचुलयति चोळेन निभृतम्।